तमस्य द्या वा पृथिवी सचेतसा विश्वेभिर्देवैरनुषुष्ममावताम् यदैल् कृण्वानो महिमानमिन्द्रियं पीत्वी सोमस्य क्रतुमा अवर्धताः तमस्य विष्णुर्महिमानमोजसां शुन्दधन्वान्मधुनो विरप्सते देवेभिरिन्द्रो मघवासयावभिर्वृत्रञ्जघन्वा अभवद्वरेण्या वृत्रेण यदहिना बिभ्रदायुधा समस्थितायुधये शंसमाविदे विश्वेते अत्र मरुतः सहत्मनावर्धन्नुग्रमहिमानमिन्द्रियम् यज्ञान एव व्यबाधत स्पृधा प्रापश्यद्वीरो अभिपौंस्यम्रणम् अवृश्चद्रिमवसस्य दसृजदस्तभ्नान्नाकं स्वपस्यया पृथुम् आदिन्द्रः सत्रातविषीरपत्यतवरीयोद्या वा पृथिवी अबाधताः अवाभरद्धृषितो वज्रमाय संशेवं मित्राय वरुणाय दाशुषे इन्द्रस्यात्रतविषीभ्यो विरप्सिन ऋघायतो अरं हयन्तमन्यवे वृत्रं यदुग्रोः व्यवृश्चदोजसापो बिभ्रतन्तमसा परीवृतम् या वीर्याणि प्रथमानि कर्त्वा महित्वेभिर्यतमानौ समीयतु ध्वान्तन्तमो वदध्वसे हत इन्द्रो महना पूर्वभूतावपत्यताः विश्वे देवासो अधवृष्ण्यानि ते वर्धयन्थ सोमवत्या वचस्ययाः रद्धं वृत्रमहिमिन्द्रस्य हन्मनाग्निर्नजम्भैस्तृष्वन्नमावयल् भूरिदक्षेभिर्वचनेभिर्क्वभिः सख्येभिः सख्यानि प्रवोचताः इन्द्रोधुनिं च चुमुरिं च दम्भयन् श्रद्धा मनस्याशृणुते दभीतये त्वं पुरोण्याभरास्वश्व्यायेभिर्मंसैनिवचनानि शंसन् सुगेभिर्विश्वादुरितातरेम विदोषुण उर्वियागाधमद्या